ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ नवमोऽध्यायः। श्रीभगवान् उवाच इदं तु ते गुह्यतं प्रवक्ष्याम्यनुसूयते यानौ विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमम् प्रत्यक्षावगं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धानः पुरुषा धर्मस्यास्य परन्तप अप्राप्यमान् निवर्तन्ते मृत्यु संसारवर्त्मनि। मया ततमिदं सर्वं जगद्व्यक्तमूर्तिना मत्स्यानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्यानि भूतानि पश्य मे योगमेश्वरम्। भूतभृन्न च भूतस्थो ममात्मा भूतभावना। यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम्। कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य विसृजामि पुनः पुनः। भूतग्रामीमं कृतस्त्रम् अवशं प्रकृतेर्वशात्। न च मां तानि कर्माणि निबन्धन्ति धनञ्जय। दासीनम् असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरम्। हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं। परं भावमजानन्तो मम भूतमहेश्वरम्। मोघकर्माणो मोघज्ञाना विचेतसः। राक्षसीमासूरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः। भजन्त्यन्यन्यमनसो ज्ञात्वा भूतादिव्यमाम्। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रता। नमस्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम्। अहंकर्तुरहं यज्ञस्वधा स्वदाहमहमोषधम्। मन्तो हमे वाज्यम् अहमग्निरहं हुतम्
पिताहमस्य जगतो माता दाता पितामहः वेद्यं पवित्रमोक्षारं रुक्षाम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासशरणं सुरत प्रभव प्रलयस्थानं निधानं बीजम् अव्ययम् तपाम्यहमहं वृषन् निगृह्याम्युत्सृजामि च अमृतं चैव मृत्युक्ष सदसच्चा अर्जुन त्रिविद्या मां सोपमपाप भूतपापा यज्ञेरिष्ठा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरीन्द्रलोकम् अस्वन्ति दिव्यान् देवभोगान् ते तं भक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मृत्युलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतं कामकामा लभ्यन्ते अनन्याश्चिन्तन्तो मां ये जनाः पर्युपासते तेषां नित्याभिमुक्तानां योगक्षेमौ महाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनान्तिष्यन्ति ते यान्ति देवव्रता देवान् पितॄन्याति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मद्याजिनोऽपि माम् पात्रं पुष्पं फलं तोयं यो मे भक्त्या प्रपच्छन्ति तदहं भक्त्युपहृतम् अश्नामि प्रपत्तात्मनः यत्करोपि यदश्चासि यज्जहोसि तदासि यत् परस्यसि कौन्तेय तत्कुरुस्त्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु वाप्यहम् अपि चेत् सुदुराचारो भजते मामनम्यभाक् साधुरेव समन्तव्यस् सम्भव्योऽसि हि सः क्षिप्रम् भवति धर्मात्मा सस्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ व्यपाश्रित येऽपि शुभ पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति पराङ्गतिम् किं पुनर्ब्राह्मणः पुण्या भक्त्या राजर्षयस्तथा अनित्यमसुखं लोकं
इमं प्राप्य भजस्व मां मन्मया भव मदभक्तो मध्याची मां नमस्कुरु मामे वैश्यासि युक्तवैवम् आत्मान् मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजगुह्योगो नाम नवमोऽध्यायः। ओम श्रीकृष्णार्पणमस्तु।